वन्दे सिन्दूरवर्णभं लोहिताम्बरभूषितं रक्ताङ्ग्राघशोभाढ्यं शोणपुच्छं कपीश्वरम् स्तोत्रपाठ। समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्तं सर्वभक्तरक्षकं सुकण्ठकार्यसाधकं रोजगारसाधकं समुद्रपरागामिनं नमामि सिद्धकामिनं सुशक्तितं सुकण्ठभुक्त्वान् हि योहितं वाचस्त्वमाशु गाधिर्यमाश्रयात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितं निष्म्यवन राधानाथ आपशं तदा स रामदूत आश्रयः। बाहुलोचनेन उच्छगुच्छशोभिना भुजद्वेन सोढारिन्निजांसयुग्ममास्थितौ कृतौ हि कोसलधिपौ कपीशराजसन्निधौ विधेजेशलक्ष्मणौ समे शिवं करोत वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकं सर्वनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसाख्यमाकरोत स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशा मातृगर्वहितदृशास्य वासनाकृत विभीषणेन साख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलीनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलन्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनैकम् टीकापक्षराक्षसेन्द्र सर्ववंशनाशम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशांशभूषणस्य मुद्रिका प्रदर्शकम् शोक्तपहारिणम् आघातिणम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृता महसः यथा यया त्वयोर्हितं ह्यभूतस्वकृततः सुकण्ठापतारकं रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेनियः पतेत् सुचेत्सानरः कपीशनाथ सेवावो भुन्ति सर्वसम्पदाः प्लवङ्ग
नुस्तविह नेत्राङ्गन्नन्दधरणिवत्सरे नङ्गवसरे लोकेश्वराख्यभट्टेन हनुमताण्डवं कृतम्। समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्तं सर्वभक्तरक्षकं सुकण्ठकार्यसाधकं रोजगारसाधकं समुद्रपरागामिनं नमामि सिद्धकामिनं सुशक्तितं सुकण्ठभुक्त्वान् हि यो वाचस्त्वमाशु गाधिर्यमाश्रयात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितं निष्म्यवन राधानाथ आपशं तदा स रामदूत आश्रयः। बाहुलोचनेन उच्छगुच्छशोभिना भुजद्वेन सोढारिन्निजांसयुग्ममास्थितौ कृतौ हि कोसलधिपौ कपीशराजसन्निधौ विधेजेशलक्ष्मणौ समे शिवं करोत वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकं सर्वनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसाख्यमाकरोत स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशा मातृगर्वहितदृशास्य वासनाकृत विभीषणेन साख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम्। नमामि पुष्पमौलीनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलन्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनैकम् टीकापक्षराक्षसेन्द्र सर्ववंशनाशम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशांशभूषणस्य मुद्रिका प्रदर्शकम् शोक्तपहारिणम् आघातिणम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम्। नभस्वदात्मजेन भास्वता त्वया कृता महसः यथा यया त्वयोर्हितं ह्यभूतस्वकृततः सुकण्ठापतारकं रघुत्तमो विदेहजाम् निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेनियः पतेत् सुचेत्सा नरः कपीशनाथ सेवावो भुन्ति सर्वसम्पदाः प्लवङ्गराज सत्कृपा कटाक्ष भजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्तविह नेत्राङ्गन्नन्दधरणिवत्सरे नङ्गवसरे लोकेश्वराख्यभट्टेन हनुमताण्डवं कृतम्।
सुभक्तचित्तरञ्जनम् दिनेशरूपभक्तम् सर्वभक्तरक्षकम् सुकण्ठकार्यसाधकम् रोजगारसाधकम् समुद्रपरागामिनम् नमामि सिद्धकामिनम् सुशक्तितं सुकण्ठभुक्त्वान् हि योहितम् वाचस्त्वमाशु गाधिर्यमाश्रयात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितम् निष्म्यवन राधानाथ आपशं तदा स रामदूत आश्रयः बाहुलोचनेन उच्छगुच्छशोभिना भुजद्वेन सोढारिन्निजांसयुग्ममास्थितौ कृतौ हि कोसलधिपौ कपीशराजसन्निधौ विधेजेशलक्ष्मणौ समे शिवं करोत वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकं सर्वनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसाख्यमाकरोत स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणम् फणीशा मातृगर्वहितदृशास्य वासनाकृत विभीषणेन साख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलीनं सुवर्णवर्णधारिणं गदायुधेन भूषितम् किरीटकुण्डलन्वितम् सुपुच्छगुच्छतुच्छलं कदाहकं सुनैकम् टीकापक्षराक्षसेन्द्र सर्ववंशनाशम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशांशभूषणस्य मुद्रिका प्रदर्शकम् शोक्तपहारिणम् आघातिनम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृता महसः यथा यया त्वयोर्हितं ह्यभूतस्वकृततः सुकण्ठापतारकं रघुत्तमो विदेहजाम् निपात्य वालिनं प्रभुस्ततो दशाननम् खलम् इमं स्तवं कुजेनियः पतेत् सुचेत्सानरः कपीशनाथ सेवावो भुन्ति सर्वसम्पदाः प्लवङ्गराजसत्कृपा कटाक्ष भजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्तविह नेत्राङ्गन्नन्दधरणिवत्सरे नङ्गवसरे लोकेश्वराख्यभट्टेन हनुमताण्डवं कृतम् समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्तं सर्वभक्तरक्षकं
सुकण्ठकार्यसाधकम् रोजगारसाधकम् समुद्रपरागामिनम् नमामि सिद्धकामिनम् सुशक्तितं सुकण्ठभुक्त्वान् हि योहितम् वाचस्त्वमाशु गाधिर्यमाश्रयात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितम् निष्म्यवन राधानाथ आपशं तदा स रामदूत आश्रयः बाहुलोचनेन उच्छगुच्छशोभिना भुजद्वेन सोढारिन्निजांसयुग्ममास्थितौ कृतौ हि कोसलधिपौ कपीशराजसन्निधौ विधेजेशलक्ष्मणौ समे शिवं करोत वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकं सर्वनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसाख्यमाकरोत स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणम् फणीशा मातृगर्वहितदृशास्य वासनाकृत विभीषणेन साख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलीनं सुवर्णवर्णधारिणं गदायुधेन भूषितम् किरीटकुण्डलन्वितम् सुपुच्छगुच्छतुच्छलं कदाहकं सुनैकम् टीकापक्षराक्षसेन्द्र सर्ववंशनाशम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशांशभूषणस्य मुद्रिका प्रदर्शकम् शोक्तपहारिणम् आघातिणम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृता महसः यथा यया त्वयोर्हितं ह्यभूतस्वकृततः सुकण्ठापतारकं रघुत्तमो विदेहजाम् निपात्य वालिनं प्रभुस्ततो दशाननम् खलम् इमं स्तवं कुजेनियः पतेत् सुचेत्सा नरः कपीशनाथ सेवावो भुन्ति सर्वसम्पदाः प्लवङ्गराज सत्कृपा कटाक्ष भजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्तविह नेत्राङ्गन्नन्दधरणिवत्सरे नङ्गवसरे लोकेश्वराख्यभट्टेन हनुमताण्डवं कृतम् समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्तं सर्वभक्तरक्षकं सुकण्ठकार्यसाधकं रोजगारसाधकं समुद्रपरागामिनं नमामि सिद्धकामिनं सुशक्तितं सुकण्ठभुक्त्वान् हि योहितम्
वाचस्त्वमाशु गाधिर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निष्म्यवन राधानाथ आपशं तदा स रामदूत आश्रयः बाहुलोचनेन उच्छगुच्छशोभिना भुजद्वेन सोढारिन्निजांसयुग्ममास्थितौ कृतौ हि कोसलधिपौ कपीशराजसन्निधौ विधेजेशलक्ष्मणौ समे शिवं करोत वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकं सर्वनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसाख्यमाकरोत स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणम् फणीशा मातृगर्वहितदृशास्य वासनाकृत विभीषणेन साख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधातकम् नमामि पुष्पमौलीनं सुवर्णवर्णधारिणं गदायुधेन भूषितम् किरीटकुण्डलन्वितम् सुपुच्छगुच्छतुच्छलं कदाहकं सुनैकम् टीकापक्षराक्षसेन्द्र सर्ववंशनाशम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियम् दिनेशांशभूषणस्य मुद्रिका प्रदर्शकम् शोक्तपहारिणम् आघातिणम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृता महसः यथा यया त्वयोर्हितं ह्यभूतस्वकृततः सुकण्ठापतारकं रघुत्तमो विदेहजाम् निपात्य वालिनं प्रभुस्ततो दशाननम् खलम् इमं स्तवं कुजेनियः पतेत् सुचेत्सानरः कपीशनाथ सेवावो भुन्ति सर्वसम्पदाः प्लवङ्गराजसत्कृपा कटाक्ष भजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्तविह नेत्राङ्गन्नन्दधरणिवत्सरे नङ्गवसरे लोकेश्वराख्यभट्टेन हनुमताण्डवं कृतम्।